करोतु यत् करोसि यदश्नासि यज्जुहोसि ददासि यत् यत् तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम्। यत्किमपि कर्तव्यमस्ति निष्कामभावेन करोतु अस्मिन् जगति। मदर्पितं करोतु। अतः तव पापं विनश्यति। एकं तत्त्वं जानातु, मम भक्तः कदापि न प्रणश्यति। यदि मम भक्तः अस्ति तर्हि सदा तेषां कल्याणं योगक्षेमम् अहमेव वहामि। अनासक्तरूपेण कार्यं करोतु। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भास्योपहृतं अश्नामि प्रयतात्मनः। यत्किमपि वयम् अहमेव जगतः साक्षी शुभास्व कर्मणः द्रष्टा अस्मि। अहमेव प्रलयकाले अंतिमनिधानम् अंतिमस्थानम्। अस्तु महोदय, समयः अभवत्, पर्याप्तम्। एकं श्लोकम् अन्तिम। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामेवैष्यसि वैवात्मानं मत्परायणः। ॐ परमात्मने नमः। बहु बहु धन्यवादः महोदयेभ्यः। अग्रे अस्माकं मध्ये 10 अध्यायस्य सारं वक्तुम् आगच्छति विनय शुक्ला महोदयः। नमस्सर्वेभ्यः। पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटम् नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितम्। लोके सज्जनषट्पटैरहरः भूयात् भारतपङ्कजं कलिबल गद्वंसिनः श्रेयसी। श्री परमात्मने नमः। नमस्ते। द्विचत्वारिंशत्तमो वेदः विभूतियोगो नामाख्यः 10मोऽध्यायः। एतावत्पर्यन्तं भवन्तः सर्वेपि आदितः 10मध्यायं पर्यन्तं ज्ञातवन्तः यत् विषादयुक्तः अर्जुनः आदौ विषादयोगः तस्य सांख्ययोगं कर्मयोगं सः श्रुत्वा सन्नपि सः तस्य या जिज्ञासा अस्ति सा न शान्ता। मित्राणि, भगवतः कृष्णेन पार्थस्य जिज्ञासाम् उपशमयितुं विविधयोगानाम् अर्थात् कर्म ज्ञान आत्मसंयम विज्ञान योगादीनां तत्र स्वानुचानस्य कृते अर्थात् पार्थस्य कृते उपदेशं कृतं। तथापि पार्थस्य जिज्ञासा न शान्ता। सः तत्र विषाद संपृक्तः अस्ति। अर्जुनः अधुनापि शङ्कितः अस्ति यत् कः अस्ति अस्य पृष्ठभूमेः, कः ज्ञान कर्म इत्यादि विषये बोधयति, कः अस्मान् कार्यं कर्तुं प्रेरयति इति तस्य मनसि जिज्ञासा आसीत्, प्रश्नः अपि आसीत्। अत्र गीतायाः विषये वयं सर्वेपि जानीमः यत् गीता प्रश्नोत्तरी। अत्र अनुचानः अर्जुनः गुरुः इति पदम् अलङ्करोति कृष्णः। तदानीं भगवतः कृष्णेन स्वानुचानस्य निमित्तम् अर्थात् पार्थस्य निमित्तं
विभूतियोगस्य उपदेशं कृतम्। विभूतियोगे सर्वादौ भगवता कृष्णेन अर्जुनस्य निमित्तम् एकैनेव वाक्यम् उक्तं यत् हे महाबाहो शृणु मे परमं वचः, सामान्यं वचः नास्ति। गुरुः यत् किमपि कथयति तत् सर्वं सामान्यं नास्ति इति अत्र कृष्णः अर्जुनम् उपदिशति। एवमेव श्रुत्वा बहिः निष्कासनं तद् नास्ति, गुरुः यत् किमपि वदति तत् परमं वचः, तदर्थं हे महाबाहो शृणु। किमर्थं शृणु इति अत्र कृष्णः पुनः प्रथमश्लोके वदति, वक्ष्यामि हितकाम्यया यत् ते अहं प्रीयमाणाय हितकाम्यया वक्ष्यामि तत् हे महाबाहो मम परमं वचः शृणु, सामान्यं वचः नास्ति इति। किमर्थं नाम मम विभूतिं ज्ञातुं कोऽपि समर्थवान् नास्ति। अत्र कोऽपि मम विभूतिविषये अवगन्तुं समर्थः नास्ति, भवान् एकाकी एव। तदर्थं मम परमं वचः शृणु। तत्र पुनः वदति कृष्णः, बुद्धिर्ज्ञानसमूहः, क्षमा सत्यं दमः शमः, सुखं दुःखं भवो भावो भयं चाभयमेव च। कीदृशी अस्ति अत्र तत्र विभूतियोगस्य कीदृशमस्ति विभूतियोगस्य स्वरूपं तत् सम्यक्तया प्रतिपादयति कृष्णः। पुनः केवलं एतद् तस्य मनस्य जिज्ञासा न शान्ता, तर्हि तस्य पुनः जिज्ञासाम् उपशमयितुं सः कृष्णः पुनः तत्र प्रतिपादयति, एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्मसंशयः। हे महाबाहो, एतां विभूतिं योगं यः मम एतां विभूतिं च योगं तत्त्वतः वेति सः अविकम्पेन योगेन युज्यते, अत्र संशयः नास्ति इति कृष्णः सम्यक्तया पुनः प्रतिपादयति। एवमेव सम्पूर्णेऽस्मिन् अध्याये कृष्णः बारं स्वानुचानं प्रचोदयति, कथयति। अत्र केवलम् अर्जुनस्य निमित्तमेव प्रचोदनं न, वयं सर्वेपि प्रशिक्षकाः, अस्माकं कृते अपि भगवता कृष्णेन प्रचोदितं। किमुक्तं तदहं विस्तरेण वदामि। अत्र भगवता कृष्णेन प्रथमश्लोके अन्तिमे श्लोके च सम्यक्तया सुपपादितमस्ति यत् आदौ कृष्णेन उक्तं मम परमं वचः शृणु, हे महाबाहो मम परमं वचः शृणु। आदौ गुरुः पाठयति, आदौ परमं वचं श्रावयति, अनन्तरं केवलं श्रावणेन एव ज्ञानं न वर्धते। पुनः कृष्णः अर्जुनं पृच्छति, कथयति, किं ज्ञातेन तवार्जुन? अर्थात् केवलं प्रचोदनं पाठनम् एव न, अनन्तरं प्रश्नकरणमपि भवेत्। तदर्थं कृष्णः पुनः पृच्छति अर्जुनं, किं ज्ञातेन तवार्जुन? बहुनैतेन किं ज्ञातेन तवार्जुन? विशिष्टभ्याः मिदं कृष्णम् एकांशेन स्थितो जगत्। अहम् एतत् सर्वम् उक्तवान् अस्मि, एतत् सर्वम् अहम् उक्तवान् स्वविभूतिविषये अपि अहं बहु किमपि प्रतिपादितवान् अस्मि, तथापि भवान् किम् अवगतवान् अर्जुन? कथय। वयं सर्वेपि प्रशिक्षकाः, प्रतिदिनं वयं पाठयामः, केवलं पाठनमेव न, छात्रान् वयम् अनन्तरं पृच्छामः, भोः किम् अवगतवन्तः भवन्तः इति। कथय, किं भवन्तः ज्ञातवन्तः एतावत्पर्यन्तं कथयन्तु। तदानीमेव तत्र अनुचानस्य जिज्ञासायाः उपशमनं भविष्यति इति अत्र सम्यक्तया प्रतिपादयति। तत्र आदितः दशमाध्यायपर्यन्तं तस्य विविधयोगानां माध्यमेन जिज्ञासां तदानीमपि न शक्यते चेत् स्वविभूतिं प्रकटयति, अनन्तरं प्रश्नमाध्यमेन अपि अत्र अर्जुनं प्रेरयति। अहं
एतावत् स्वोऽवसरं प्रदत्तवतेभ्यः समन्वयगणेभ्यः धन्यवादान् वितीर्य स्ववचांसि अत्रैव विरमामि। नमो नमः सर्वेभ्यः, धन्यवादाः। धन्यवादः। एतस्मात् परं तत्र एकादशमध्यायं प्रस्तौति श्रीमान् दिवाकरमणि पाठी महोदय। नमो नमो महोदय, धन्यवादः। ईशावास्यमिदं सर्वं यत्किञ्चित् जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मा गृहः कस्यचित् धनम्। गीता गौरवस्य कार्यक्रमस्य शृङ्खलान्तर्गत बौद्धिक सत्र सम्पूर्ति गीताध्याय सारकथनसत्रेऽस्मिन् अहं भवतीनां च हार्दम् अभिनन्दनं करोमि। यथैकादशाध्याय सारकथनम् अस्मदीयो विषयो वर्तते, तत्रादौ मयैकः ईशावास्योपनिषदः एकः मन्त्रः मङ्गलाचरणत्वेन प्रस्तुतः। तस्य मन्त्रस्य आदिपादत्वे एतस्य अध्यायस्य सारः मया मङ्गलाचरणे कथितः। प्रीति महोदय, धन्यवादः। ईशावास्योपनिषदः एकः मन्त्रः मङ्गलाचरणत्वेन प्रस्तुतः। तस्य मन्त्रस्य आदिपादत्वे एतस्य अध्यायस्य सारः मया मङ्गलाचरणे कथितः। तत् कथम् इति श्रूयन्ताम्। अर्जुनः भगवतः कृष्णस्य विराट् रूपं द्रष्टुम् अविशत्। तदा भगवान् तस्मै दीर्घदृष्टिं यच्छति। तत् किमर्थम्? यतः भासमानं भगवन्तं भास्करं साक्षात् आभ्यां चक्षुभ्यां न द्रष्टुं शक्नुमः। एतदर्थं यन्त्रस्य आवश्यकता भवति। तदर्थं भगवान् तस्मै दृष्टिं दत्तवान्। अस्तु, भगवान् तमर्जुनं विराट् रूपं दर्शयति। यथा नभः स्पृशन्तीप्तमनेकवर्णं व्याप्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतं न गीतानि समं च विष्णो यावा पृथिव्योऽन्तमन्तरं हि व्याप्तं त्वयैकेन सच्च सर्वा दृष्ट्वाद्भुतं रूपं उग्रं तवेदं लोकत्रयं तत्प्रथितं महात्मन्। एतादृशं रूपं दृष्ट्वा अर्जुनः अत्यन्तं भयाक्रान्तः भूत्वा कम्पते। किमर्थं सः कम्पते? यतः सम्पूर्णे चराचर ब्रह्माण्डे यस्य व्याप्तिः तेन गुणभीतः वर्तते। यथा श्रीमद्देवी भागवते सप्तमस्कन्धे देवी गीतायां भगवती देवेभ्यः आत्मनः यथा योर्मस्तकं भवेत् यस्य चन्द्रसूर्यौ च चक्षुषि विश्वं हृदय विद्याहुः पृथिवी गगनं स्थितं नभस्थलं नाभिसरो ज्योतिश्चक्रमूलस्थलं महल्लोकस्तु ग्रीवा स्यात् तनुलोको स्थितम् तपोलोकोरराज्यस्थो सत्यलोकाधरस्ति मुखभग्निः समाख्यातो दिवारात्रि च पक्ष्मणि। तथैव अर्जुनः भगवतः कृष्णस्य विशालं रूपं दृष्ट्वा भयाक्रान्तः अभवत्। वस्तुतः सूक्ष्मदृष्ट्या शक्तिरेव सम्पूर्णानां सृष्टीनां सम्पूर्णानां देवानां च मूलकारणं भवति। श्रीमद्भागवतं पश्यामः, तत्रापि दशमस्कन्धे सम्पूर्ण भागवतस्यारूपायां
रास पंचाध्याय्यां गोपिभ्यः भगवान् स्वकीयं विराट रूपं प्रदर्श्य अनुग्रहीतवान्। अतः वयं वक्तुं शक्नुमः यत् एतस्मिन् विशेषरूपेण यस्मिन् ईश्वरः विशेषरूपेण श्रूयते तस्मै एव आत्मनः मूलरूपं प्रदर्श्य अनुग्रहं करोति। एवं प्रकारेण स ईश्वरः सम्पूर्णं ब्रह्माण्डं स्वीय विग्रहेण आच्छादयति। सर्वत्र तस्यैव च व्याप्तिः वर्तते। विश्वास है वो बड़ा चीज होता है, आप उसका सस्ता में काम कराते हैं। देवः सर्वभूतेषु गूढः सर्वव्यापी सर्वभूतान्तरात्मा कर्माध्यक्षः सर्वभूताधिवासः साक्षी चेता केवलो निर्गुणश्च। केवलं स एकः ईश्वरः अस्ति। सः प्रत्येकस्मिन् जीवे निगूढः, यतः सः सर्वगतः सर्वजीवानाम् अन्तःकरणः च अस्ति। सः सर्वकर्मणाम् अध्यक्षः, तस्य च स्वामी अस्ति। सर्वेषु जीवेषु सः एव निवसति। सः समग्र लौकिक कार्याणां महासाक्षी, यः चार्येषु परस्परं सम्बद्धम् आनयति। स विलक्षेपः प्रहीनः, यस्मिन् न भावः न कोऽपि गुणः वर्तते इति शम् इत्येव उक्त्वा अहं स्वकीयां वाणीं निर्मामि। धन्यवादः। नमो नमः। धन्यवादः, कोटिशः धन्यवादः। अग्रे 12 अध्यायस्य सारं वक्तुम् अहं पङ्कज शर्मा महोदयम् आह्वयामि। धन्यवादः। ॐ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगत्। नमस्कारः। अहं 12 अध्यायस्य सारः। अस्मिन् अध्याये 20 श्लोकाः सन्ति। अत्र अस्मिन् अध्याये आरम्भे एव अर्जुनः भगवन्तं श्रीकृष्णं पृच्छति, एवं सततयुक्ताये भक्ता स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। अर्थात कृष्ण, ये अनन्य प्रेमिणः भक्तजनाः भवतां भक्तिं कुर्वन्ति, भवन्तं पूजयन्ति, भवतः भजनं कुर्वन्ति, ते तथा च ये निर्गुणब्रह्मणः पूजां कुर्वन्ति तयोः मध्ये कः उत्तमः। भगवान् श्रीकृष्णः वदति, मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमाः मताः। अर्थात ये जनाः मयि एव एकाग्रभूताः भवन्ति, मयि एव स्वकीयं सर्वं स्थापयन्ति, ते एव मे प्रियाः भवन्ति। अहं तेषामेव ते यथा मां पूजयन्ति अहं तथैव तेभ्यः तद् ददामि। पुनः अस्मिन्नेव अध्याये ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्ति उपासते। अर्थात ये सर्वविधं ममैव परायणं कुर्वन्ति, ममैव पूजां कुर्वन्ति, सर्वं मयि एव सर्वम् अर्पयन्ति, तेषाम् अहं सर्वदा चिन्तयामि। तेषाम् अहं समुद्धर्तां मृत्युसंसारसागरात् भवामि न चिरात् पार्थं मय्यावेशितचेतसाम्। अर्थात तेषां मृत्योः भयः सर्वेभ्यः भवति, तेषाम् अहं संसारसागरात् अस्मात् दूरीकरोमि, मृत्योः भयात् दूरीकरोमि, तेभ्यः मृत्योः भयमपि न भवति, तेषाम् अहम् उद्धारं करोमि इति भगवान् श्रीकृष्णः स्वयं वदति। मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवशिष्यामि मय्येव अतः पूर्वं न संशयः। भगवान् श्रीकृष्णः वदति, ये जनाः मय्येव स्वकीयां बुद्धिं स्वकीयं मनः ये मय्येव स्थापयन्ति, तैः चिन्ता न करणीया, तेषाम् ऊर्ध्वगतिः अवश्यमेव भविष्यति इति। अस्मिन्नेव अध्याये पुनः अस्माभिः स्थितप्रज्ञः कथं भवितव्यः इति भगवान् श्रीकृष्णः वदति। यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः।
अर्थात् यः अधिक यदा सुखस्य वार्ता भवति, यः अधिकः हर्षितः अपि न भवति, अधिक दुःखी अपि न भवति, सः मे प्रियः भवति। अधिक सुखमपि न यः करोति, अधिक दुःखी अपि न भवति, सः मे प्रियः भवति इति भगवान् श्रीकृष्णः वदति। समः शत्रौ च मित्रे च यथा मानापमानयोः शीतोष्ण सुख दुःखेषु समः सङ्गविवर्तितः। अर्थात् शत्रुः मित्रतां मध्ये यः अधिकं न चिन्तयति, अधिक उद्विग्नः न भवति, मानं भवतु वा अपमानं भवतु, सः तत्र क्लेशं न करोति, अधिकं न चिन्तयति, उष्णता भवतु वा शीतलता भवतु, यः तत्रापि निवासम् उष्णतायामपि वासं कर्तुं शक्नोति, शीतलतायामपि वासं कर्तुं शक्नोति, सः एव स्थितप्रज्ञः इति भवति इति भगवान् श्रीकृष्णः वदति। तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः। अर्थात् यस्य कस्यापि यदि निन्दा भवति अथवा स्तुतिः भवति, सः सन्तुष्टः सर्वविधप्रकारेण येन केनचित् अपि प्रकारेण यस्य समीपे यत्किमपि अस्ति तस्मिन्नेव यः सन्तुष्टः भवति, सः भक्तः मे प्रियः भवति इति भगवान् श्रीकृष्णः अस्मिन् अध्याये वदति। अयम् अध्यायः भक्तियोगनामकः अध्यायः अस्ति। भक्तेः 9 प्रकाराः भवन्ति रामायणादिषु उक्तमेव। श्रवणं, कीर्तनं, स्मरणं, पादसेवनम्, अर्चनं, वन्दनं, दास्यं, सख्यम्, आत्मनिवेदनम्। धन्यवादः। कोटिशः धन्यवादः। अग्रे वयं सर्वे पञ्चमोऽध्यायं त्यक्तवन्तः, किन्तु इदानीम् अस्माकं मध्ये बालकृष्णमहोदय मिश्रः उपस्थितः। अतः पञ्चमोऽध्यायस्य सारं वक्तुम् अहं गोपालकृष्णमहोदयम् आह्वयामि। अस्तु, धन्यवादः महोदय। ओम ध्येयं सदा परिभवाग्नमभीष्टदोहम् तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दम्। वन्दे महापुरुषते चरणारविन्दम्। नमः सर्वेभ्यः सर्वेभ्यश्च। मम कृते विषयः अस्ति पञ्चमस्य अध्यायस्य सारतत्त्वं निवेदनं करणीयं। तो पञ्चमाध्यायस्य नाम अस्ति कर्मसन्न्यासयोगः। तर्हि सर्वप्रथमं पञ्चमेऽध्याये अर्जुनः वदति सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संससि यच्छ्रेययोरेकं तन्मे ब्रूहि सुनिश्चितम्। नाम कर्मणां सन्न्यासं, कर्मणां त्यागं करोमि, त्यागपूर्वकम् उपभोगं करोमि, अथवा तस्य योगपूर्वकं वहनं करोमि, कर्मणां योगं करोमि। किं वक्तुम् इच्छति इत्यस्मिन् मम संशयः अस्ति। एतयोः मध्ये कः श्रेष्ठः, कः श्रेयः, कल्याणकरः, एतस्मिन् विषये भवन्तः कृपया मां बोधयन्तु इति। तदा श्री भगवान् श्रीकृष्णः वदति सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्म सन्न्यासात् कर्मयोगो विशिष्यते। इत्युक्ते नाम तत्र कर्मयोगस्य प्रधानतां वदति भगवान्। यत् तत्र सन्न्यास इच्छन्ति चेत् कर्तुं शक्नुवन्ति कर्मणां सन्न्यासं, किन्तु ततः पूर्वम् उपभोगपूर्वम् इत्युक्ते योगः भवति, तदनन्तरं तस्य विरतिः भवति। एकः एवमपि जनः भवति यत् यस्य पार्श्वे धनं नास्ति, तर्हि सः वदति यत् अहं स्वीकर्तुं न इच्छामि, किन्तु तस्य मनसि इच्छा भवति,
किन्तु यस्य पार्श्वे धनमपि अस्ति तथापि सः तस्य उपयोगं तथा न करोति, सः वदति यत् अहम् उपयोगं न करोमि, तदा नाम संन्यासभावना तदा एव एवं भवति। तथैव भगवान् अपि वदति यत् संन्यासः कर्मयोगश्च, कर्मयोगः तथा च संन्यासः निःश्रेयसकरावुभौ तयोस्तु कर्मसंन्यासात् कर्मयोगो विशिष्यते। तत्र कर्मयोगस्य एव महत्तां वर्णयति यत् कर्म एव करणीयं। तत्र पूर्वम् उक्तमपि अस्ति कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। तर्हि इत्युक्ते कर्मणि एव अधिकारः। तस्य अर्थमपि बहवः जनाः भिन्नरूपेण कुर्वन्ति, तत्तु भिन्नविषयः। किन्तु तदनन्तरम् अयं प्रश्नः भवति यत् ज्ञेयः सः नित्य सन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। इत्युक्ते यः मनुष्यः रागद्वेष इत्यादि द्वन्द्वान् अतीत्य त्यागं कृत्वा सुखपूर्वकं बन्धनात् मुक्तः भवति। कथं मुक्तः भवति? यः घृणां न करोति, इत्युक्ते सर्वैः सह प्रेम्णा भाव्यमिति, न द्वेष्टि न काङ्क्षति, न तु कस्यापि आकाङ्क्षां करोति। तादृशं कर्म करणीयं, तदेव अस्ति नाम निष्काम कर्म। तदेव अग्रे पूर्वं तु कामना भवति, तदा तु तत्र पुनः कर्मे लिप्तः भवति जनः, तस्मात् तस्य लिप्तता कर्मे न भवेत्। अतएव तत्र ध्वनि राजन् महोदय किमपि वदति वा? अस्तु, तर्हि प्रश्नः अग्रे भवति यत् कर्मयोगे स्थितः यः जीवः अस्ति तस्य जीवस्य लक्षणं किम्? तस्य वर्णनं करोति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते कुर्वन्नपि लिप्यते। इत्युक्ते यः योगयुक्तः विशुद्धात्मा अस्ति, यस्य मनसि तत्र छल राग द्वेष मोह काम क्रोधादि दोषाः न सन्ति, तादृशः जनः, तथा विजितात्मा जितेन्द्रियः, यः इन्द्रियाणां यः जयं प्राप्तवान् जितेन्द्रियः अस्ति, सर्वभूतेषु आत्मनि पश्यति, यथा स्वयमेव स्वयं व्यवहर्तुम् इच्छति तथैव अन्यस्मिन्नपि, इत्युक्ते ब्रह्मणः स्वरूपमिति मत्वा यः व्यवहारं करोति, तथा च यः कर्म मध्ये न लिप्तः भवति स एव अग्रे ब्रह्मं प्राप्नोति अथवा मोक्षं प्राप्नोति। अग्रे पुनः तत्र वर्णयति ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा। इत्युक्ते नाम कर्मयोगी यः भवति सः तु कर्म फलान् परब्रह्मं समर्प्य करोति, किन्तु तस्य भावना कीदृशी भवेत्? भावना निष्काम भावना भवेत्, तदा एव सः सफलः भवति अग्रे। कथं कीदृशं? नाम वदति यथा पद्मपत्रमिवाम्भसा, यथा कमलस्य पद्मस्य पत्रं भवति, तस्य जलं स्पर्शं कर्तुं न शक्नोति, उपरि यथा विकसितः भवति, तथैव यः कर्म करोति किन्तु तस्मिन् लिप्तः न भवति नरः, स एव ब्रह्मं प्राप्नोति अथवा नाम कर्म त्यागपूर्वकं फलं तत्र सः करोति। अग्रे पुनः नाम वदति ज्ञानेन तु तज्ज्ञानं येषां नासितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परम्। इत्युक्ते अज्ञानतत्त्वानां प्रकाशनाय, अज्ञानतत्त्वस्य प्रकाशनं कथं भवति?
मनुष्यः यदा तत्त्वज्ञानं प्राप्नोति तदा, किन्तु तस्य दिव्यप्रकाशस्य प्रकाशनं परमात्मनः आदित्यवत् ज्ञानं भवति, तेनैव भवति। महोदय जी, पञ्चनिमेषः एव समयः अस्तु अस्तु समापनीयः। अस्तु अस्तु, एकनिमेषः केवलम् इतोपि अन्तिमे वदति कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां। नाम यः सांसारिक इच्छानां तथा च क्रोधादि विकाराणां यः पूर्णतया मुक्तः भवति सः, तथा च यः स्वरूपसिद्धः आत्मज्ञानी आत्मसंयमी योगी यः भवति सः सर्वप्रकारेण परब्रह्म परमात्मनं प्राप्नोति। अतः इत्युक्ते कर्म करणीय मूल कर्म संन्यास योगस्य संन्यासधारणम् इति न, कर्म करोतु किन्तु तस्मिन् कर्मणि लिप्तः न भवतु, संलिप्तः न भवति, यत् द्वितीयं तत्र भावनापि न भवेत् यत् अहं कुर्वन् अस्मि, परमात्मा कारयति अथवा भगवतः इच्छा अस्ति एवं किमपि कृत्वा यत् करोति तदा परब्रह्मणः स्वरूपं प्राप्तुं शक्नोति। अन्तिमम् एतत् पद्यम् उक्त्वा अहं विरमामि। भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। इत्युक्ते नाम एवं प्रकारेण जनाः यज्ञतपसां तपस्या ये कुर्वन्ति तथा च यज्ञादिकं ये कुर्वन्ति तादृशाः जनाः तथा च हितैषिणः परमदयालुवः एव शान्तिं प्राप्नुवन्ति। नमो नमः, धन्यवादः। धन्यवादः। अग्रे त्रयोदशो अध्यायस्य सारं वक्तुम् अहं दीनदयाल महोदयं प्रार्थयामि यत् त्रयोदशो अध्यायस्य सारं प्रस्तुतयति। दीनदयाल महोदयः। नास्ति? अस्तु, अग्रे चलामि। अस्मिन् एव क्रमे अस्माकं मध्ये उपस्थिताः सन्ति ये अस्मभ्यं सर्वदा एव सततं निरन्तरं मार्गदर्शनं यच्छन्ति, कुशलसंयोजकाः समन्वयकाः च। समन्वयकेषु अहम् आदरणीयाः राधा महोदयाः प्रार्थयामि यत् चतुर्दशोऽध्यायस्य सारकर्थनं वदन्तु इति। राधा महोदया। धन्यवादः। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यस्तवै वेदैः साम्पदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः देवाय तस्मै नमः। समादरणीयाः संस्कृत बान्धवाः, सादरं नमस्कारः। गीतागौरवम् आधृत्य समायोजितायाम् अस्यां गोष्ठ्यां सर्वेषां स्वागतम्। गीतायाः एकस्यैव शब्दस्य यदा शब्दमेव वयं स्वीकुर्मः चेत् पञ्चन्यूनः किं जीवनम् एव न्यूनः अस्ति, तथापि अल्पः समयः अस्ति, समयस्य सीमा अस्ति। अहं प्रयत्नं करोमि चतुर्दश अध्यायस्य किञ्चित् सारं वक्तुं। द्वितीयश्लोकस्य सारम् अहं वदामि। इदं ज्ञानोपाश्रित्य मम साधर्म्यमागताः सर्गे अपि नोपजायन्ते प्रलये न व्यथन्ति च। इदं ज्ञानोपश्रित्य
पूर्वश्लोके ईश्वरेण एतयोः विशेषणयोः माध्यमेन उत्तम पर इति ज्ञानस्य महिमा वर्णिता आसीत्। तस्य ज्ञानस्य अनुभवः तस्य शरणं ग्रहणं भवति। तस्य ज्ञानस्य अनुभवेन सर्वे संशयाः मेटिताः भवन्ति। स च ज्ञानमूर्तिः भवति। मम साधर्म्य आगताः तज्ज्ञानमाश्रित्य जनाः मम स्वधर्मं प्राप्नुवन्ति। अर्थात् यथा मम कर्ता भोक्ता च नास्ति, यथा श्रीकृष्णः वदति यथा मम कर्ता भोक्ता नास्ति तथैव तेषां कर्ता भोक्ता च नास्ति। यथा अहं सर्वदा विरक्तः निर्विघ्नः अस्मि तथैव ते अपि भवन्ति। बुद्धिमान महापुरुषाः ईश्वर सदृशाः विरक्ताः दुर्गुणविहीनाः च भवन्ति। परन्तु ते ईश्वरवत् जगतः सृष्टि पालन विनाश कार्यं कर्तुं न समर्थाः भवन्ति। आम्, केषुचित् योगेषु योग अभ्यासात् किञ्चित् शक्तिः भवति, परन्तु सा शक्तिः ईश्वरस्य शक्तिः समाना नास्ति। यतः सः कुञ्जन योगी अस्ति, अर्थात् अभ्यास द्वारा किञ्चित् बलं प्राप्तवान् अस्ति। परन्तु ईश्वरः युक्त योगी इति अर्थात् ईश्वरे शक्तिः सर्वदा स्वतः एव भवति। ईश्वरः सर्वं कर्तुं समर्थः, कर्तुम् अन्यथा कर्तुं समर्थः। अस्तु, धन्यवादः। किञ्चित् पूर्णमेव न जातं, 5 निमेषाः अभवत् वा? नैव म्यूट् कृतवती एवं चिन्तितवती अभवत्। किञ्चित् तदागतमासीत्। यतः सः गुञ्जन योगी अस्ति, अर्थात् अभ्यास द्वारा किञ्चित् बलं प्राप्तवान् अस्ति। परन्तु ईश्वरः युक्त योगी इति अर्थात् ईश्वरी शक्ति सर्वदा स्वतः एव भवति। योगिनः शक्तिः सीमितं भवति, परन्तु ईश्वरस्य शक्तिः असीमितं भवति। सर्गे अपि नोपजायन्ते। अत्र अपि सप्तेन ते मेधावी महापुरुषाः महासृष्टे आरम्भे अपि न जायन्ते इति सूचयति। महासृष्ट्यादौ 14 लोकाः, तेषु लोकानां शासकाः च सृज्यन्ते, परन्तु ते महापुरुषाः न सृज्यन्ते। अर्थात् कर्म प्रभावात् पुनः शरीरं न धारयितुं प्रयोजनम्। प्रलये न व्यथन्ति च। महाप्रलये सर्वे चराः स्थावराः च समागमन्ति। नश्यन्ति, समुद्रः उदेति, पृथ्वी च मञ्जति। 14 श्लोकेषु कोलाहलः भवति। सर्वे जीवाः दुःखं प्राप्नुवन्ति, नश्यन्ति च। महाप्रलये तु ते मेधावी, ये ईश्वरे रताः सन्ति, ते मेधावी महापुरुषाः किमपि दुःखं न सम्मुखीभवन्ति, न क्रोधः न च उपद्रवः। यदि ते महापुरुषाः प्राप्ताः तत्त्वे गतिः अशान्तिः च अस्ति, तर्हि ते महापुरुषाः कथं दुःखं प्राप्नुयुः? महासर्गे अपि न जायमानाः, महाप्रलये अपि न व्यथितः इति अर्थः ज्ञानी पुरुषाणां भवति। तत्र प्रकृत्य गुणविरह पूर्णविरह, तत्र वेदना चञ्चलता प्रकृति संबंध विरक्तः च अभवत्। अतः प्रकृति संबंधात् जन्म मरण रहितस्य महापुरुषस्य जन्म मरण दुःख आदि न भवति। आशयः कारण शरीरेण सह संबंधः, करण शरीरात् विरह च
निर्विकल्पः स्यात् भवति। धन्यवादः। कोटिशः धन्यवादः। अस्माकं मध्ये उपस्थिताः सन्ति श्रीमन्तः दिव्यरञ्जन महोदयः। अहं महोदयान् प्रार्थयामि यत् 15 अध्यायस्य सारम् अस्मान् बोधयन्तु इति। दिव्यरञ्जन महोदयः। नास्ति महोदयः। अस्तु, अग्रे चलामः। इदानीम् अस्माकं मध्ये उपस्थिताः सन्ति श्रीमन्तः हिरश्मेधारी महोदयः। महोदयान् प्रार्थयामि यत् 16 अध्यायस्य सारम् अस्मान् बोधयन्तु। ओम प्रपन्ना पारिजाताय तोतवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतये नमः। ज्ञानमुद्राय कृष्णाय गीतामृतये नमः। गीतार्पणम् अमृतं ते भगवते कृष्णाय नमः। कृष्णाय नमः। नहीं श्रूयते वा? तत्र केषाञ्च ध्वनिः तत्र बाधिता आसीत् मध्ये। ध्वनिः श्रूयते महोदय। अस्तु, कृष्णं वन्दे जगद्गुरु। आत्मीयाः संस्कृतबान्धवाः, भगवन् सप्तमाध्यायस्य 15 श्लोके सुकृतिनो मूढाः आसन्नं भावमाश्रिताः नमां प्रपद्यन्ते इति उक्तम्। बुरे कर्म करने वाले, आदि प्रकृति को धारण करने वाले लोग मनुष्य मेरा भजन नहीं करते। इत्येषु पदेषु तत्र आसुरपदिवताम् उच्च 16 श्लोके सुकृतिनः मां भजन्ते। पुण्य कर्माणा ये जना भवन्ति ते मां भजन्ति। इत्येषु पदेषु देवी सम्पत्तिवतां संकेतरूपेण तत्र वर्णनं भवति। पुनः सप्तमाध्यायस्य अन्तिमे श्लोकद्वये अर्जुनः अष्टमाध्यायस्य आरम्भे सप्तप्रश्नान् पृच्छति। तेषां प्रश्नानाम् उत्तरेषु पूर्णोऽयम् अध्ययनः भवति। भगवान् सप्तमाध्यायस्य आरम्भे यं विज्ञानसहितं ज्ञानं कथयितुं प्रतिज्ञां कृतवान्, तेन विज्ञानेन सहितं ज्ञानं कथयितुं नवमे अध्याये विषयारम्भं कृतवान्। अस्मिन्नेव नवमे अध्याये 12 श्लोके अपि आसुरीं राक्षसीम् आसुरीं चैव प्रकृतिं मोहिनीं श्रुताः इति पदैः आसुरी सम्पत्तां 13 श्लोके देवीं प्रकृतिं श्रुताः भजन्ते इति पदैः देवी सम्पत्तिपत्ता तत्र संक्षेप वर्णनं कृत्वा दशमाध्यायस्य 11 श्लोकं यावत् ज्ञानविज्ञानयोर्विषयं तत्र प्राह। दशमाध्यायस्य 11 श्लोकात् परं भगवता देवी आसुरी सम्पत् विस्तारेण वर्णिता, परन्तु भगवता प्रभावेण प्रभाविता सन् अर्जुन भगवता स्तुतिं तत्र कृतवान्। एवञ्च पुनः विभूतिं कथनाय तं प्रार्थितवान्। तो विभूति वर्णयन् भगवान् दशमाध्यायस्य अन्तिमे श्लोके अर्जुनं वदति यत् त्वया अधिकज्ञानस्य किं तत्र अधिकज्ञानस्य उद्देश्यम्? अहं तु समग्रे संसारे एकेन अंशेन व्याप्तः अस्मि इत्येतदर्थं तत् स्वरूपं यस्य एकस्मिन् अंशे समग्र संसारे स्थितः तद् द्रष्टुम् उत्सुकः अर्जुनः 11 अध्यायस्य आरम्भे भगवान् तादृश अर्जुनाय 11 अध्याये भगवान् स्वं विश्वरूपं दर्शयितुं तत्र प्रार्थितवान्। अर्जुनाय स्वं विश्वरूपं दर्शयित्वा भगवान् 11 अध्यायस्य तत्र
पंचाशत्तमे अथ च पंचपञ्चाशत्तमे श्लोके अनन्य भक्ति महिमा एवं च तं स्वरूपं बोधितवान् तथा अर्जुन सगुण निर्गुण उपासकानां श्रेष्ठता विषये द्वादशाध्यायस्य पंचमे श्लोके पृच्छति यत् भगवान् सगुण उपासकानां वर्णनं कृत्वा त्रयोदशे चतुर्दशे च अध्याये तत्र विंशे श्लोके निर्गुणस्य विषये वर्णनं कृतवान् तथा अर्जुन चतुर्दशस्य अध्यायस्य एकविंशे श्लोके गुणातीत लक्षणम् आचरणं गुणातीत उपायान् पृच्छति तृतीये भवान् षड्विंशे श्लोके माञ्च यो व्यभिचारेण योगेन सेवते इत्येतैः पदैः तत्र व्यभिचारिणी भक्ति गुणातीत उपायं एतन्नाम अभिचारे दैवी सम्पत्तिः व्यभिचारेण आसुरी संपत्ति संकेतः कृतः समासेन ज्ञातव्यम् अव्यभिचारे दैवी सम्पत्तिः पुनः व्यभिचारेण आसुरी संकेतः सः अव्यभिचारिणी भक्ति कथं प्राप्येत एतद् तत्र बोधयितुं पञ्चदशाध्यायः तत्र प्रारब्धः तत्र तृतीये अशङ्गशस्त्रेण दृढेन चित्वा 15वें अध्याय मध्ये अस्ति तत् तो पदे आश्रय संपत् कारण रूप संगात संजायते काम तो संगस्य अस्माकं शास्त्रेषु बहु विशेषेण तत्र प्रतिपादितमस्ति संगस्य संसारो नाम संसारस्य आसक्ति तो त्यागं कृत्वा संगात प्रकटा देवी संपत्ति वार्ता कथिता पुनः चतुर्थे श्लोके त्वमेव चाद्यं पुरुषं प्रतदे पदैः शरणागति रूप देवी संपत्ति वर्णनं कृतवान् अर्थान्तरे भगवत् शरणागतिं च यान्ति तो तेषाम् आत्मी संपत्तिवतां संकेतः तत्र कृतः पुनश्च एकोन तत्र अन्तिमे अध्याये स सर्वविद् असम्मूढः मां सर्वभावेन भजति इत्येतेन पदेन अत्र देवी सम्पत्तिवताम् अर्थात् अधिकारिणां वर्णनं विहितम् अर्थान्तरे ये भगवन्तं न भजते तेषाम् आश्रय सम्पत्तिवतां तत्र अनधिकारिणां वर्णनं कृतम् अनेन प्रकारेण अर्जुनस्य अन्येषां प्रश्नानां कारणेन एतावता भगवते तत्र देवी आश्रय संपत्ति प्रतिविस्तरेण कथनान्तरं न प्राप्त तो अर्जुन कश्चित् प्रश्न अवशिष्टः अतः भगवान् अस्मिन् षोडशे अध्याये देवी अप्सरी सम्प्रदायाः विस्तारेण वर्णनम् आरभत अस्माकं सप्तसंशुद्धिर्ज्ञानयोगं व्यवस्थिते दानं दमस्य यज्ञस्य स्वाध्यायस्तमः तत्र पंचदशे अध्याये नवदशे श्लोके भगवान् ब्रूयात् यः मां पुरुषोत्तमं जानाति स सर्वविध प्रकारेण मामेव भजति अर्थात् स मम अनन्य भक्तः जायते अनेन प्रकारेण एकमात्रं भगवन्तम् उद्दिश्य सदके दैवी सम्पत्ति स्वतः प्रतिष्ठिता भवति अतः भगवान् प्रथमेषु त्रिषु श्लोकेषु क्रमशः भावाः आचारं पुनः भावञ्च आधृत्य देवी संपत्ति वर्णयति अभयम् अभयं नाम अनिष्टस्य अत्र अन्येपि सन्ति अनिष्ट को आशंका अनिष्ट की आशंका से मनुष्य के भीतर जो घबराहट होती है तन्नाम भयम् तो तस्य भयस्य सर्वदा अभाव अभयम् तो भयात्मिकं तत्र भवति बाह्यम् आन्तरिकं च चोराः लुण्ठकाः व्याघ्राः सर्वे इत्यादि प्राणिभ्यः पुनश्च वयं केचन वयं तस्य न कुर्वन्ति बीडि सिगरेट् अफीम गांजा मदिरा इत्यादि व्यसनानां तत्र त्यागं विचार्य व्यसनी विक्रयी सह स्वमित्रतां तत्र विच्छेदं यद् भयं कुर्वन्ति नाम सङ्गस्य त्यागे या भयते जायते तद् आन्तरिकं अत्र देवी सम्पत्तौ सर्वप्रथमम् अभयं पदस्य तात्पर्यं यत् भगवतः शरणे
शरणापन्न यदि केनचित् चिन्तव्य चेत् सर्वभावेन सह भगवद्भजनं कुर्यात् सो सः सर्वत्र अभयो जायते। तो भगवान श्री राम कथयति यत् सत्कृदेव प्रपन्नाय तवास्मि इति ज्ञायते अवयं सर्वभूतेभ्यो ददाम्येतत् व्रतं मम वाल्मीकि रामायणे। यदि नाम स्मृति एकवारमेव तत्र तव अस्मि भो भगवन् तव अस्मि इति यदि वदति सः सर्वेभ्यः भूतेभ्यः अभयं भवति इति मम व्रतं भवति। पुनः तत्र मनुष्य जीवने भोगे रोग भयं कुले च्युति भयं वित्ते विपालात् भयं मोहे दैन्य भयं बले भयं रूपे जनाया भयं शास्त्रे वाद भयं गुणे खल भयं कायात्तात् भयं सर्वं वस्तु भयावह वैराग्यमेव भयं वैराग्यमेव अभयमस्ति सर्वं त्यक्त्वा तो वर्ण आश्रम इत्यादि अनुसारं कर्तव्यपालनं करणीयं। तस्मिन्नेव भगवता आज्ञा विरुद्धं ये तत्र आचर्यते तो तादृशम् एवमेव तत्र अस्ति यत् बहु विस्तरेण समयोपि जातः। तो चल हर जर गुरु ढर जगत डर करनी में सार रब्बन डरासो बनडा गलिया खाली मार। एतादृशं तत्र जीवनमस्ति। वस्तुतः अस्माकं मनुष्याणां जीवनं कदापि भयेन रहितं न भवितुमर्हति। एतद् अत्यन्तं कठिनमस्ति। तु प्रवचनं बहु सरलमस्ति। पर उपदेश विष्णु बहुते रावण बहुते पर उपदेश कुशल बहुते रे जे आचरैते नर न करिते यदि वयं नाम देवी संपत्ति आश्रमपति ज्ञातम्। अस्माकं ये कार्य कर्तव्यमस्ति वयं शिक्षकरूपेण स्मः छात्रीरूपेण स्मः पितृरूपेण स्मः पुत्ररूपेण स्मः तदा अस्माकं किं दायित्वं भवति यद् सार्वभौमस्तरभूतेषु व्यापश्यति सम्पण्डितः पुनः अत्र केवलं तत्र उद्देश्य स्पर्शमात्रमेव यदि अस्माभिः तत्सर्वं समायोजितमस्ति तदेव तावत् विरमामि। धन्यवादः। पुरुषः धन्यवादाः। अस्मिन् एव क्रमे अभिषेक पाण्डे महोदयेन प्रस्तुयते सप्तदशोऽध्यायस्य सारम्। धन्यवादः। वरि स्पष्टा गच्छति। आगच्छति आगच्छति। जन्म संसार बंधनात् विमुच्यते तस्मै विष्णवे विष्णवे। भगवन्तं वन्दनां कृत्वा आरम्भं करोमि सप्तदशाध्यायम्। अस्मिन् सप्तदशे अध्याये एकः प्रश्नः अस्ति अर्जुने। अर्जुनः प्रश्नं करोति भगवन्तं श्रीकृष्णं यतोहि ये जनाः शास्त्रानुकूलम् अथवा शास्त्रानुसारेण पूजनादिकं कुर्वन्ति अथवा यज्ञम् आचरन्ति अथवा तपं कुर्वन्ति किं तेषां पूजनं किं तेषां यज्ञं किं तेषां कीदृशी भवति अस्मिन् विषये कृपया मम शङ्कायाः समाधानं। तदा भगवान् श्रीकृष्णः वदति यत् पश्यतु सर्वेषां जनानां हृदि अथवा यदि श्रद्धा उत्पन्ना भवति सा श्रद्धा अस्मिन् जन्मनि कृतेन पुण्येन एव न बहुनाम् अस्माकं जन्मनां भवति पुण्यं। तेन पुण्येन संस्कारेण च साक्षात् सा एव श्रद्धा स्वाभाविकी श्रद्धा उच्यते। स्वभावजा स्वाभाविकी श्रद्धा
तया श्रद्धया एव जनाः त्रिविधाः भवन्ति। प्रथम सात्विक जनाः, द्वितीय राजस जनाः, तृतीय तामस जनाः। सात्विक राजस तामस जनाः त्रिविधाः भवन्ति। तेषां सर्वविध आचरणं कार्यं सर्वविध तद्वत् एव भवति। ये सात्विक जनाः भवन्ति ते सात्विक कार्ये एव संलग्नाः भवन्ति। ये राजस जनाः भवन्ति तेषां स्थितिः अपि राजस जनाः तेषां राजसी स्थितिः एव भवति। और एवं तामस जनाः भवन्ति तेषाम् आचरणं गुणं पुनः तेषां यज्ञादिकं कर्म सर्वमपि किं भवति तामसी एव भवति। तेषां प्रवृत्तिः वदतु सर्वमपि। अब सात्विक जनाः किं कुर्वन्ति? सात्विक जनाः शास्त्रानुसारेण शास्त्रनियमानुसारेण ये नियमाः शास्त्रेषु लिखिताः वर्तन्ते तेन आधारेण किं कार्यं कुर्वन्ति। एवं तदेव मात्रं न, तेषां लक्ष्यं किं भवति तत्कर्तुं तद् फलाकाङ्क्षया विना तत्कार्यं ते सम्पादयन्ति। फलाकाङ्क्षा न भवति तेषां कार्ये, फलाकाङ्क्षा न भवति, फलस्य आकाङ्क्षा न भवति। अतः ते सात्विक जनाः, तेषां यज्ञं तेषां कार्यं सात्विक कार्यम् उच्यते। तथैव राजस जनाः भवन्ति, राजस जनाः कार्यं तु कुर्वन्ति, देवयजनं कुर्वन्ति, यज्ञं कुर्वन्ति, परन्तु तेषां लक्ष्यं भवति, तेषाम् उद्देश्यं भवति। उद्देश्यं फल आकाङ्क्षा आधारेण यद् यज्ञम् आयोज्यते, यद् यज्ञं क्रियते तैः तदनाम राजसयज्ञम्। पुनः तामस जनाः किं कुर्वन्ति? तामसी जनाः भूतप्रेतादि इत्यादि डाकिनी शाकिनी इत्यादीनां पूजनं कुर्वन्ति। तेषां प्रवृत्तिः अपि तादृशमेव भवति। अतः विचिन्त्य सर्वमपि करणीयम्। ये सात्विकाः भवन्ति ते सत्त्वगुणं वर्धयन्ति, तेन आधारेण ईश्वरस्य प्राप्तिः। ये राजस जनाः भवन्ति अस्मिन् एव संसारे ते आवागमने सर्वदा संलग्नाः भवन्ति। कारणम् आकाङ्क्षा अस्ति। अतः इच्छायाः यदा समाप्तिः, यावत् समाप्तिः न भवति तावत् ईश्वरस्य प्राप्तिः न भवति। तथैव अगर तदपि जनाः वदन्ति हरि ओं तत्सत् इति वदन्ति खलु, तत्सत् ओं तत्सत् इत्यस्य कः अभिप्रायः? इत्यस्य अभिप्रायः स एव ईश्वरः ओंकारस्वरूपः, स एव ईश्वरः तत् इति शब्देन जनाः वदन्ति। के वदन्ति? राजस जनाः वदन्ति। सात्विक जनाः ओंकारेण इति चिन्तयन्ति, ओंकार स्वरूपं चिन्तयन्ति। तथैव तामसी जनाः सत् इति स्वरूपं चिन्तयन्ति। भिन्न भिन्न मार्गेण भिन्न भिन्न जनाः चिन्तयन्ति, तेषां व्यवस्था अपि तादृशी एव। अतः भगवान् श्रीकृष्णचन्द्रः अर्जुनम् उद्दिश्य वदति, पश्यतु ये जनाः येषां मानसिक अर्थात् मनसा वाचा कर्मणि यदि ईश्वर प्राप्तेः साधनं रूपेण यदि कार्यं क्रियते तदा तस्य स्थितिः सम्यक् भवति, स एव ईश्वरं प्राप्नोति इत्येव उक्त्वा स्ववाणीं विरमामि। धन्यवादः। धन्यवादः भ्राता। अग्रे अस्माकं मध्ये उपस्थिता अस्ति मीना भगिनी। चतुर्थो अध्यायस्य सारम् उपदिश्यति अस्माकं मध्ये। मीना भगिनी। धन्यवादः भगिनी। यथा अहम् आदिता अस्मि चतुर्थो अध्यायनिमित्तम्, अतः अहं प्रारम्भं करोमि। अस्य अध्यायस्य नाम ज्ञान कर्म संन्यास योगः वर्तते। अस्मिन् अध्याये 42 श्लोकाः सन्ति। अस्मिन् अध्याये श्रीकृष्णः अर्जुनाय दत्तस्य दिव्यज्ञानस्य
प्राचीनोत्पत्तिं प्रकाशयति तस्मिन् विश्वासं दृढं करोति। सः कथयति यत् एतदेव शाश्वतं ज्ञानं यत् सः प्रारम्भे सूर्यदेवं प्रति प्रचारितवान्। ततः पारम्परिकपद्धत्या एतत् ज्ञानं निरन्तरं राजऋषिभ्यः प्राप्तम्। इदानीं सः स्वप्रियमित्राय महाभक्ताय अर्जुनाय इदं ज्ञानं प्रकाशयति। तदा अर्जुनः प्रश्नं करोति यत् सम्प्रति तस्य पुरतः स्थितः श्रीकृष्णः कथं युगपूर्वं सूर्यदेवं प्रति एतत् ज्ञानं प्रचारयितुं शक्नोति स्म। अस्य प्रतिक्रियारूपेण श्रीकृष्णः तस्य अवतारणानां रहस्यं प्रकाशयति। ते व्याख्यायन्ते यत् बहूनि मे व्यतीतानि जन्मानि तव अर्जुन ता अन्यः वेद सर्वाणि न त्वं वेत्ति परन्तप अजोऽपि सन्निवयात्मा भूतानामि ईश्वरोऽपि सन् प्रकृतिं स्वाम् अधिष्ठाय सम्भवाम्य आत्ममायया। स कथयति ईश्वरः अजः नित्यः अस्ति, तथापि सः स्वस्य योगमय शक्त्या धर्मं स्थापयितुं पृथिव्यां प्रकटितः भवति। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। अनन्तरं सः कथयति ईश्वरस्य जन्म कर्म च दिव्यमस्ति, तथा च सः भौतिक विकारैः दूषितः भवितुं न शक्नोति। ये रहस्यमिदं जानन्ति ते भक्त्या निमग्नाः तिष्ठन्ति। तत्प्राप्ते अनन्तरं न पुनः लोके जन्म न कुर्वन्ति। जन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतः त्यक्त्वा देव देहं पुनर्जन्म नेति मामेति सोऽर्जुन। तदनन्तरम् अस्मिन् अध्याये कर्म स्वरूपं व्याख्यातं। कर्म अकर्म प्रतिसिद्धि कर्म संबद्धात् सिद्धान्तः त्रयं च चर्चा कृता। सः कथयति चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागतात् तस्य कर्तारमपि मां विद्धे कर्तारम् अव्ययम्। सः वदति प्रकृतेः यथा त्रयः गुणाः सन्ति तथैव तदाधारेण कर्मणा निर्वर्तन्ते। अतः पूर्णभक्त्या ज्ञानेन च यज्ञ संस्कारः कर्तव्यः। ज्ञाननौकायाः सहायेन महापापी अपि लौकिकदुःखसमुद्रतया लङ्घयितुं शक्नोति इति श्रीकृष्णः वदति। अनन्तरं श्रीकृष्णः गुरुरूपः अर्जुनं ज्ञानस्य खड्गेन हृदयेन उत्पद्यमानं संशयं छित्त्वा उत्थाय युद्धस्य कर्तव्यं निर्वहतु इति वदति इति उक्त्वा अहं विरमामि। धन्यवादः। कोटिशः धन्यवादः। अस्मिन् एव क्रमे वयं सर्वे अग्रे चलामः। इदानीम् आभारवचनं वक्तुम् अहं रञ्जीत तिवारी महोदयम् आह्वयामि। महोदय अस्ति वा? अष्टादश अत्र न लिखितम्। सुनील महोदय तत्र नाम लिखितमस्ति। सर्वेभ्यो नमो नमः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय
गोविंदाय नमो नमः गोविंदाय नमो नमः। अष्टादशाध्यायः मोक्ष संन्यास योगो नाम अध्यायः अस्ति। अस्मिन् अध्याये जनः केन प्रकारेण मोक्षं प्राप्स्यति भगवान् श्रीकृष्णः श्री भगवान वाच यज्ञदान तपः कर्म न त्याज्यं कारमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणाम्। यज्ञदानं तपश्चैव कर्म न त्याज्यम्। यतोहि यज्ञ दानं तपश्च एतानि कर्माणि बुद्धिमतः मनुष्यान् पवित्रं कुर्वन्ति। एतदर्थम् एतानि कर्माणि मनुष्याः न त्याज्यानि। न देष्टि कुशलं कर्म कुशलेनानुसज्यते त्यागी समाविष्टो मेधावी छिन्न संशयः। यः जनः अकुशलं कर्मं प्रति द्वेषं करोति कुशले कर्मे न आसक्तः भवति सः शुद्धः सात्विकः संशयरहितः बुद्धिमान् त्यागी च अस्ति। अग्रिम श्लोके भगवान उक्तवान् अर्जुनः सर्वभूतेषु येनैकं भावमप्यमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम्। येन ज्ञानेन मनुष्याः पृथक् पृथक् प्राणिषु एकम् अविनाशिनं परमात्मानं विभाग रहितं समभावेन स्थितं पश्यति तत् ज्ञानं सात्विकं ज्ञानम्। मुक्तसंगो नहं वादी धृत्युत्साहसमन्विता सिद्धिसिद्धो निर्विकारः भगवत्कर्ता से वदति यः कर्ता आसक्ति रहता अहंवादी अहंकार से वचनं न वदति भैरुत्साहेन समन्वितयुक्तः कार्यसिद्धे च हर्षशोकादिविकारैः रहितः सः सात्विकः उच्यते। सुख केन प्रकार सुख मनुष्य लभेत सुख से सुखम पिदानि त्रिविधम शृणु मे भरतर्षभ रमते यत्र सुखान्तं च निगच्छति यत्तदग्रे विस्मयो परिणामेन तत्सुखं सात्विकं प्रोक्तमात्मबुद्धिप्रसादजम्। यस्मिन् सुखे सात्विकमनुष्यः भजने ध्यानेन सेवाभ्यासेन च रमते सुखान्तं सत्सुखम् अभ्यासकाले आरम्भकाले यद्यपि विषतुल्यं प्रतीयते परञ्च परिणामे अमृततुल्यं भवति तत्सुखं सात्विकं प्रोक्तम्। ये सात्विक पुरुष से शक्ति पुरुषाणां विषये भगवान उक्तवान् राजपुरुष निषेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम् परिणामे विस्मयो तत्सुखं राजसं स्मृतम्।
भगवान् यत् सुखं विषयेन्द्रिय संयोगात् भवति भोगकाले अमृततुल्यं प्रतीयते परिणामे तुल्यं भवति तद् राजसं सुखम् उच्यते। येन बलस्य वीर्यस्य बुद्धेः धनस्य उत्साहस्य परलोकस्य च नाशभूतेन देशेन्द्रियभ्यां संयोगेन भवन्तं सुखं परिणामे तद् विषयतुल्यम् उच्यते। यत्तनग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतं तामसुखम् उक्त्वा यत्सुखं भोगकाले पञ्चनिमेषः एव समयः भविष्यति। अधुना तु एकनिमेष यत्सुखं भोगकाले परिणामे आत्मानं मोहितं कुर्वन् निद्रालस्य प्रमादेभ्यः जातं सुखं तामसम् समो तमसौचं शान्तिराजवमेव च ज्ञानं विज्ञानं ब्रह्म कर्म स्वभावजम्। भगवान श्री कृष्ण अर्जुन प्रति ब्राह्मणानां कृते किं कर्तव्यम् उक्तवान्। क्षमा क्षमा अन्तःकरणस्य निग्रहः इन्द्रियाणां दमनं धर्मपालनाय कष्टं सहनं तपः कायाभ्यन्तरशुचि शुद्धता इति ब्राह्मणानां कृते कर्म उक्तवान्। अपरस्य अपराधान् क्षमा इति शान्तिः मन इन्द्रिय शरीरं च सरलम् आर्जवं वेदशास्त्राणाम् अध्ययनम् अध्यापनं च वेदशास्त्रे ईश्वरस्य परलोकाय श्रद्धा भवेत्। एतत् ब्राह्मणानां कर्म भवेत् भगवान् उक्तवान् अर्जुनः। यदि समय भवेत् तर्हि अग्रे वक्तुम् अहं भावे समय पूर्ण। इदानीं समयः भवति। अन्येषां धन्यवादः सर्वेभ्यो नमो नमः। पुनीत महोदयेभ्यः कृते। अस्तु अग्रे चलामः। इदानीम् अस्माकं मध्ये उपस्थिताः सन्ति श्रीमन्तः दिव्यरञ्जन महोदयान् प्रार्थयामि यत् पञ्चदशोऽध्यायस्य सारम् अस्मान् बोधयन्तु इति। दिव्यरञ्जन महोदय। हरि ओम। ओम पावकान सरस्वती वाजेभिर्वाजीवती यज्ञं वष्टो धिया वचो। ओम शांति शांति शांति। अत्र उपस्थिताः समेपि समादरणीयाः अस्माकं संस्थानस्य अधिकारिणः प्रशिक्षणसमन्वयकाः अथ च आदरणीयाः संस्कृतमातृः स्तवकाः प्रशिक्षकाः। अद्य गीताविषयमवलम्ब्य सत्रमेतत् आयोजितं वर्तते। तत्र पञ्चदशम् अध्यायम् आधृत्य किञ्चित् वक्ष्ये। सर्वप्रथमं तु वयं पश्यामः पञ्चदश अध्यायस्य पञ्चदश अध्याय पुरुषोत्तमयोगः। अत्र
मुख्यतया ना बोल के वैसा यह विषय वैसा रिप्लाई आता है सब सो अस्ति परमपदस्य प्राप्ति विष्णुपदं कथं प्राप्नोति मनुष्यः। अर्थात यत् परमपदं मोक्षं वा वयं परिकल्पयामः तत्सर्वं मनुष्यः कथं प्राप्नोति, मनुष्यः कीदृशः भवति, आत्मपरमात्मस्य चर्चा अत्र कृता वर्तते। नहीं हुआ तत्र मुख्यतः प्रकृतेः यथार्थस्वरूपम् अस्मिन् अध्याये अस्मभ्यं द्रष्टुं लभते, वयं द्रष्टुं शक्नुमः। तत्र प्रतिमनुष्यस्य कृते भागाः त्रयः सन्ति। ज्ञानस्य त्रयः भागाः। किं किं ज्ञातव्यं मनुष्येण? तत्र अस्ति प्रथमं प्रकृतिविषयकज्ञानं, द्वितीयं वर्तते आत्मविषयकज्ञानं, तृतीयम् अस्ति परमात्माविषयकज्ञानम्। एतत् ज्ञानत्रयम् अस्माभिः सर्वाः ज्ञातव्यम्। प्रकृतिविषयकम्, आत्माविषयकम् अथ च परमात्माविषयकं ज्ञानम्। यथा वर्तते कि यदि सूर्यं दर्पणे पश्यामः चेत् दर्पणस्य अपरभागे सूर्यः एव अस्ति, तथैव अस्माकं परमात्मा अथ च प्रकृति एतयोः बिम्ब प्रतिबिम्ब भावेन जीवं वयं पश्यामः। वयं कथयितुं शक्नुमः एतयोः प्रतिबिम्बं जीवः वर्तते। तत्र प्रकृतेः प्रतिबिम्ब मुक्तः भूत्वा जीवस्य परमं कर्तव्यम् अस्ति परमात्मस्य बिम्बं प्रति कथं गच्छेत्। तत्र मार्गः अस्ति आध्यात्मिकमार्गः। यदि जीवः आध्यात्मिकमार्गम् अनुसरति चेत् जीवः प्रकृतिमार्गात् च्युतः भूत्वा परमात्मां प्रति गन्तुम् अर्हति। तर्हि अस्माकं जीवनस्य एकं लक्ष्यं तु आध्यात्मिकमार्गम् अनुसरणीयः इति भवेत् एव। अस्मिन् विषये एव भगवान् श्रीकृष्णः एतं विषयम् अवलम्ब्य जीवं वदति कि अस्मिन् संसारे ये प्राणिनः सन्ति, देहधारिणः सन्ति, ते किं? ते अश्वत्थवृक्षाः। अश्वत्थवृक्षं जीवेन सह भगवान् श्रीकृष्णः तुलनां करोति। पुनः अयम् अश्वत्थः कः? तत्र ऋग्वेदे एक मन्त्रः अस्ति, एका ऋचा अस्ति, द्वा सुपर्णा संयुजा सखाया समानं वृक्षं परिशस्व जाति। अत्रैव वृक्ष अस्ति, तत्र वृक्षत्वेन अश्वत्थ इत्यस्य वर्णनम् अस्माकं लभते। तो अश्वत्थस्य चर्चा अत्र किमर्थं विहिता अस्ति? यतोहि अश्वत्थवृक्षः तादृशः अस्ति यः तत्र यदि वयं पश्यामः परिवर्तनशीलोऽयं वृक्षः। तत्र अस्माकं ये गुणाः सन्ति तत् अस्मासु यत् रसाः सन्ति तत् सर्वम् अश्वत्थेन सह अत्र कल्पना जाता अस्ति। यत् छन्दः शब्दः अस्ति तत्र अस्मिन्नेव अध्याये प्रथमः श्लोकः ऊर्ध्वमूला मधशाखम् अश्वत्थं प्राहुरभ्य छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अर्थात एतम् अश्वत्थं यः जानाति सः एव वेदं जानाति वा सः एव वेदवित् अस्ति। यः एतम् अश्वत्थं न जानाति सः वेदवित् नास्ति।
अनेन एतत् स्पष्टमस्ति यत् भौतिकज्ञानमस्ति। भौतिकज्ञानं ज्ञानेन सह आत्मज्ञानम् अस्माभिः नूनमेव ज्ञातव्यम्। यदि आत्मज्ञानं वयं न जानीमः तर्हि केवल भौतिकज्ञानेन तत्र कश्चन लाभः नास्ति वा वयं तत् परमं पदं विष्णुपदं यदस्ति तत् प्राप्तुं न शक्नुमः। तो विष्णुपदं प्राप्तुं तत् परमं पदं प्राप्तुं आत्मज्ञानम् अस्माभिः नूनमेव ज्ञातव्यम्। तत्रैव अग्रिमः श्लोकः अधश्वर्धं प्रसितास्तस्य शाखा पुनः प्रवृत्तता विषयप्रवाला अधश्य मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। अर्थात अयं यः अश्वत्थः अस्ति तत्र उक्तं कि अयं यः अश्वत्थः वा पिप्पलशब्दः अस्ति, पिप्पलवृक्षः सः विचित्रवृक्षः यस्य किमस्ति न महामूलं तु उपरि, किन्तु अस्य बहूनि मूलानि यत् जड भवति तत् अध नीचे पक्षे वर्तते। अत्र अध पश्यामः वा उपरि पश्यामः, अस्य चतुर्पक्षे सत्व रज तम ये गुणाः सन्ति शाखा माध्यमेन विस्तृताः सन्ति। अस्य यद् वल्कलम् अस्ति वल्कलैः सह अत्र सम्बन्धः अस्ति, रूप रस गन्ध इत्यादि अस्य वल्कलैः सह सम्पर्कः वर्तते। येषां विकासः नित्यं परिवर्तनशीलः विकासः अस्ति। अस्य विकासः कदापि न समाप्तिर्जायते, स्वयं नियमः अस्ति। तथैव या आत्मा अस्ति वा जीवात्मा अस्ति परिवर्तनशील संसारः संचरति गच्छति इति संसारः वयं पठामपि जानीमः कि प्रतिक्षणं संचरति गच्छन् अस्ति, सः एव संसारः अस्ति। तेन सह अयं संसारः किमस्ति परिवर्तनशीलः अस्ति, प्रतिक्षणम् अस्य परिवर्तनं भवति। अतः अस्माकं परमं कर्तव्यमस्ति कि वयं आध्यात्मिकं पथम् अनुसृत्य जीवात्मा परमात्मा प्रकृति एतेषां सम्यक् ज्ञानं कृत्वा स्व आत्मा प्रकृतिः अपसार्य परमात्मां प्रति सञ्चालयितुं वा परमात्मां प्रति गतिं कारयितुम् आध्यात्मिकपथम् अनुसृत्य यदि वयं स्वकार्याणि कुर्मश्चेत् नूनमेव अस्माकं आत्मा अस्ति तत्र परमं पदं वयं प्राप्तुं शक्नुमः। प्रायः अयमेव सारांशः अस्य अध्यायस्य। एतावदेव उक्त्वा अहं पुरुषः धन्यवादः। इदानीम् अग्रे वयं सर्वे आभारवचनं वक्तुं रञ्जीत महोदयं आह्वयामि। सर्वेभ्यो नमो नमः। पूर्वम् एकं वाक्यं वक्तुम् इच्छामि। मम ध्वनिः श्रूयते वा निजि महोदय? आम् आम् श्रूयते। द्वादश अध्यायस्य आरम्भे अर्जुनः पृच्छति यत् सगुण साकार उपासनां ये कुर्वन्ति अथ च अव्यक्त निर्गुण निराकार उपासनां ये कुर्वन्ति ते के श्रेष्ठा इति। तु भगवान् श्रीकृष्णः वदति यत् यः मम उपासनां करोति सः श्रेष्ठः तु भवति एव, परञ्च यः अव्यक्त देहाभिमानं त्यक्त्वा यः मम उपासनां करोति
सः अपि मम कृते मम शरणम् आगच्छति। अनन्तरम् अत्र अस्माकं ये कार्यक्रमाः प्रचलन्ति तस्य कार्यक्रमस्य मूलभूताः अस्माकं निदेशक महोदयं प्रति अहं हार्दं कार्तज्ञं व्यवहरामि। पुनश्च विगतेभ्यः बहु वर्षेभ्यः येषां संरक्षणे वयं सर्वे शिक्षकाः प्रशिक्षकाः कार्यं कुर्मः तादृशाः अस्माकं धीरजमय ठाणी महोदय प्रति अपि कार्तज्ञं व्यवहरामि। पुनश्च दिव्यरञ्जन महोदयं प्रति अपि कार्तज्ञं व्यवहरामि। राधा महोदयाम् अपि प्रतिमपि कार्तज्ञं व्यवहरामि। पुनश्च अन्ये ये शिक्षकाः प्रशिक्षकाः सन्ति तान् प्रति अपि अहं कार्तज्ञं व्यवहरामि। नमो तत्र रञ्जित महोदय अपि धन्यवादः। त्रयोदशाध्यायस्य किञ्चित् चर्चा अवशिष्टा आसीत्। सा चर्चा तत्र संक्षेपेण विहिता। अग्रे अस्तु, धन्यवादः मम पक्षतः अपि। अग्रे आर्तिक्यं भविष्यति भागवद्गीतायाः। तस्य कृते आस्था शुक्ला भगिनी, सन्ध्या गुप्ता च। जी, आस्था भगिनी एवं संध्या जी। चित्रं स्पष्टं नास्ति, समीपं गच्छति।
शोभनम् इदानीम् अस्माकं सौभाग्यमासीत् यत् तस्यां गोष्ठ्यां वयं सर्वे भागवद्गीतायाः श्रवणं कृतवन्तः। अग्रे वयं सर्वे या कापि सूचना अस्ति तर्हि यश महोदयः वदिष्यति सूचना।